श्री सूर्यसहस्रनाम स्तोत्रम्। अस्य श्री सूर्यसहस्रनाम स्तोत्रस्य वेदव्यास ऋषिः अनुष्टुप् छन्दः सविता देवता सर्वाभीष्टसिद्ध्यर्थे जपे विनियोगः। ध्यानम् ध्येयः सदा सवित्रमण्डलमध्यवर्ती नारायणः सरसिजासन सन्निविष्टः। केयूरवान् मकरकुण्डलवान् किरीटी हारी हिरण्यमय वपुर्धृतशङ्खचक्रः। स्तोत्रम् ॐ विश्वविद्युविजित्कर्ता विश्वात्मा विश्वतोमुखः विश्वेश्वरो विश्वयो निर्नियतात्मा जितेन्द्रियः। कालाश्रयः कालकर्ता कालः कालनाशनः महायोगी महासिद्धिर्महात्मा सुमहाबलः। प्रभुर्विभुर्भूतनाथो भूतात्मा भुवनेश्वरः भूतभव्यो भवितात्मा भूतान्तःकरणं शिवः। शरण्यः कमलानन्दो नन्दनो नन्दवर्धनः वरेण्यो वरदो योगी सुसंयुक्तः प्रकाशकः। प्राप्तयानः परप्राणः पूतात्मा प्रियतः प्रियः। नयः सहस्रपात् साधुर्दिव्यकुण्डलमण्डितः। अव्यङ्गधारी धीरात्मा सविता वायुवाहनः समाहितमदिदाता विधाता कृतमण्डलः। कपर्दी कल्पपाद्रुद्रः सुमना धर्मवत्सलः समायुक्तो विमुक्तात्मा कृतात्मा कृतिनाम्बरः। अविचिन्यतपुः श्रेष्ठो महायोगी महेश्वरः कान्तः कामिरादित्यो नियतात्मा निराकुलः। कामः कारुणिकः कर्ता कमलाकरबोधनः सप्तिरचिन्त्यात्मा महाकारुणिकोत्तमः। सञ्जीवनो जीवनाथो जयो जीवो जगत्पतिः अयुक्तो विश्वनिलयः संविभागी वृषध्वजः। वृषाकपि कल्पकर्ता कल्पान्तकरणो रविः एकचक्ररथो मौनी सुरथो रथिनाम्बरः। सक्रोधनो रश्मिमाली तेजवारिस्वायसुः दिव्यकृदिन् कृद्यो देवो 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 दिवस्पतिः। दीननाथो हरो होता दिव्यबाहुर्दिवाकरः। यज्ञो यज्ञपतिः पूखा स्वर्णरेता परावरः। परापरज्ञस्तरिणिं सुमाली मनोहरः प्राज्ञपतिः सूर्य सविता विष्णुरंशुमान्। सदा गतिर्गन्धर्वो विदितो विधिरासुगः पतङ्गः पतगः स्थाणुर्विहङ्गो विहगो वरः। हरियस्सो हरिताश्वश्च हरिदस्सो जगत्प्रियः त्र्यम्बकः सर्वदमनो भावितात्मा विसग्वरः। आलोकलोकनाथो लोकालोकनमस्कृतः कालः कल्पान्तको वनिस्तपनः सम्प्रतापनः। विलोचनो विरूपाक्षः सहस्राक्षः पुरन्दरः सहस्रस्मिर्मिहरो विविधाम्बरभूषणः। खगः प्रतर्दनो धन्यो अयगो वाग्विशारदः श्रीमान् शिशिरो वाग्मी श्रीपति श्रीनिकेतनः। श्रीकण्ठः श्रीधरः श्रीमान् श्रीनिवासो वसुप्रदः कामचारी महामायो महोग्रो विदितामयः। तीर्थक्रियावान् सुनयो विभक्तो भक्तवत्सलः कीर्ति कीर्तिकरो नित्य कुण्डली कवचीरथी। हिरण्यरेता सप्तास्व प्रियतात्मा परं तपः बुद्धिमानमरश्रेष्ठो जिष्णुः पाकशासनः। समुद्रो धनुदो धाता मान्धाता कस्मलापः तमोघ्नो ध्यान्तः वह्निर्होतान्तःकरणो गुः। पशुमान् प्रियतानन्दो भूतेश श्रीमतांवरः नित्योदितो नित्यरथ सुरेश सुरपूजितः। अजितो विजितो जेता जन्मस्थावरात्मकः जीवानन्दो नित्यगामी विजेता विजयप्रदः। पर्जन्योऽग्निः स्थितस्तेयः स्थविरोथ निरञ्जनः प्रद्योतनोरथारूढ सर्वलोकप्रकाशकः। ध्रुवो मेषी महावीर्यो हंस संसारतारकः सृष्टिकर्ता क्रियाहेतुर्मार्तण्डो मरुताम्बतिः। मरुत्वान्दहनस्तष्ट्वा भर्गो यरुमाकपिः वरुणेशो जगन्नाथ कृतकृत्य सुलोचनः। विवस्वान् भानुमान् कार्यः कारणस्तेजसां निधिः असङ्गामी तिग्मासुरधर्मांसुर्दीप्तिदिधिः।
सहस्रदीतिर्वर्धग्नः सहस्तान् सुरदिवाकरः गवस्तिमान् दीधितिमान्स्त्रग्वी मणिकुलद्युतिः भास्करः सुरकार्यज्ञः सर्वज्ञेश्चिणदीतिः सुरज्येष्ठः सुरपतिर्बहुज्ञो वचसां पतिः तेजो निधिर्बृहत्तेजा बृहत्कीर्तिर्बृहस्पतिः अहिमानोर्जितो धीमानामुक्तः कीर्तिवर्धनः महावैद्यो गणपतिर्धेनेशो गणनायकः तीव्रप्रतापनस्तापीतापनो विश्वतापनः कार्तस्वरो हृति हृषिकेशः पद्मानन्दो तिनन्दितः पद्मनाभो मृताहारः स्थितिमान् केतुमान् नभः अनाद्यन्तोच्युतो विश्वो विश्वामित्रो घृणिर्विराट् आमुक्तो कवचो वाग्मी कंचुकी विश्वभावनः अनिमित्तगतिः श्रेष्ठ शरण्यः सर्वतोमुखः विगाही वेणुरस समायुक्तः समाकृतुः धर्मकेतुर्धर्मरतिः संहर्ता सम्ययो रमः यमः प्रणतार्तिहरो वायु सिद्धकार्यो जनेश्वरः नभो विहागनः सत्य सवितात्मा मनोहरः हरिहरिहरो वाय ऋतुः कालानलद्युतिः सुखसेव्यो महातेजा जगतामेककारणं महेन्द्रो विष्णुतः स्तोत्रं स्तुतिहेतुः प्रभाकरः सहस्रकर आयुष्मान् अरोष सुखदः सुखी व्याधिः सुखदः सौख्यं कल्याणः कलतां वरः आरोग्यकारणं सिद्धिर्वृद्धिर्बृहस्पतिः हिरण्यरेता आरोग्यं विद्वान् बन्धो बुधो महान् प्राणवान् धृतिमान् धर्मो धर्मकर्ता रुचिप्रदः सर्वप्रिय सर्वसः सर्वशत्रुविनाशनः प्रांशुर्विद्योतनोद्योता सहस्रकिरणाकृति केयूरीभूषणोद्भासी भासितो भासनोन्नलः शरणार्थ्यहरो होता खद्योतः खगसत्तमः सर्वद्योतेतो भवद्योतः सर्वद्युतिकरोमतः कल्याणः कल्याणकरः कल्यकरः कविः कल्याणकृत कल्यवपुः सर्वकल्याणभाजनम् शांतिप्रियः प्रसन्नात्मा प्रशान्तः प्रशमप्रियः उदारकर्मा सुनयः सुवर्चा वर्चसोज्ज्वलः वर्चस्वी वर्चसामी शस्त्रैलोक्येशो वसानुगः तेजस्वी सुयसा वर्ष्मि वर्णाध्यक्षो बलिप्रियः यशस्वी तेजोनिलयस्तेजस्वी प्रकृतिस्थितिः आकाशगः शीघ्रगतिरासुगो गतिमान् खगः गोपतिर्ग्रह देवेशो गोमानेक प्रभंजनः जनिता प्रजनो जीवो दीप सर्वप्रकाशकः सर्वसाक्षी योगनित्यो नभस्वानरसुरान्तकः रक्षोन्घ्नो विघ्नस्मनः क्रीटी सुमनः प्रियः मरीचिमाली सुमतिः कृताभिख्य विशेषकः शिष्टाचार शुभाचार स्वराचारात् तत्परः मंदारो मठरो माठरो वेणुः क्षुधापः क्षमापतिर्गुरुः सुविष्टो विशिष्टात्मा विधेयो ज्ञानशोभनः महाश्वेतः प्रियोज्ञेय सामगो मोक्षदायकः सर्ववेद प्रगीतात्मा सर्ववेदलयो महान् वेदमूर्तिश्चतुर्वेदो वेदभृद्वेगपारगः क्रियावानशितो जिष्णुर्वरीयान्सुर्वरप्रदः व्रतचारी व्रतधरो लोकबन्धोरलङ्कृतः अलङ्काराक्षरो वेद्यो विद्यावान् विदिताशयः आकारो भूषणो भूष्यो भूष्णुर्भुवनपूजितः चक्रपाणिर्ध्वजधरः सुरेशो लोकवत्सलः वाग्मीपतिर्महाबाहो प्रकृतिर्विकृतिर्गुणः अंधकारापः श्रेष्ठो युगावरतो युगाधिकृत् अप्रमेयः सदा योगे निरहङ्कारः ईश्वरः शुभप्रदः शुभशास्ता शुभकर्मा शुभप्रदः सत्यवान् श्रुतिष्मानुश्चरणकारो वृद्धिरो नलः बलवृद्धलो वर्धमानतिमान् बलिनाब्बरः अनङ्गो नागराजेन्द्रः पद्मयो निर्गणेश्वरः संवत्सर ऋतुर्नेता कालचक्रप्रवर्तकः पद्मेक्षणः पद्मयोनिं प्रभावानमरः प्रभुः सुमूर्तिः सुमतिः सोमो गोविन्दो जगदादिजः पीतवासा कृष्णवासा दिग्वासा स्त्रियादिगः अतीन्द्रियोऽनेकरूपः स्कन्दः परपुञ्जयः शक्तिमानः जलदृग्भास्वान् मोक्षहेतुरयो निजः सर्वदर्शी जितादर्शो दुःस्वप्नशुभानसान्नासनः माङ्गल्यकर्ता तरणिर्वेगवान् कश्मलापः स्पष्टाक्षरो महामन्त्रो विशाखो यजनप्रियः विश्वकर्मा महाशक्तिर्द्युतिरीशो विहङ्गमः विचक्षणो दक्ष इन्द्र प्रत्यूष प्रियदर्शनः अखिन्नो वेदनिलयो वेदविद्विजाशयः प्रभाकरो जितरिपुः सुजनो अरुणासरा सारथि
पुनासी सुरतः स्कंदो महितो मभितो गुरुः ग्रहराजो ग्रहपतिर्ग्रह नक्षत्रमण्डलः भास्करः सतानन्दो नन्दनो नरवाहनः मंगलोऽथ मंगलावान मांगल्यो मंगलावः मंगल्यचारुचरितशीर्णः सर्वव्रतो व्रते चतुर्मुख पद्ममाली पूतात्मा प्रणतार्तिः अकिंचनः सतामीशो निर्गुणो गुणवाञ्चुचिः संपूर्ण पुंडरीकाक्षो विधेयो योग तत्परः सहस्रांशो कृतुमते सर्वज्ञ सुमते सुवाक् सुवाहनो माल्यधामा कृताहारो हरिप्रियः ब्रह्मा प्रचेता प्राथित प्रयतात्मा स्त्रियात्मकः शतबिंदु शतमुखो गरीयानलल्लभप्रभः धीरो महत्तरो विप्र पुराण पुरुषोत्तमः विद्या राजाधिराजो हि विद्यावान् भूतिदः स्थितः अनिर्देश्य पपु श्रीमान् विपात्मा बहुमङ्गलः स्वस्थिरः स्वतः स्वर्णो मोक्षदो बलिकेतनः निरद्वन्द्वो द्वन्द्वः स्वर्गः सर्वगः संप्रकाशकः दयालु सूक्ष्मधि शान्तिः क्षेमा क्षेमस्थिति प्रियः भूधरो भूपतिर्भक्ता पवित्रात्मा त्रिलोचनः महावराः प्रियकृत्यात्ता भोक्ता भयप्रदः चक्रवर्ती धृतिकरः संपूर्णो अथ महेश्वरः चतुर्वेदधरो चिन्त्यो विनिन्द्यो विविधासनः विचित्रतेकाकी सप्तशप्ते परात्परः सर्वोदधिस्थितिकरः स्थितेस्थेयः स्थितिप्रियः निष्कलः पुष्कलो विभुर्वसुमान् वाशवप्रियः वसुमान् वाशवस्वामी वसुधामा वसुप्रदः बलवान् ज्ञानवास्तत्त्वमोङ्कारस्ते पुरस्थितः संकल्पयोर्निधिनकृत भगवान् कारणापः नीलकण्ठोद्धनाधश्चतुर्वेद प्रियं वदः वटकारोद्गता होरा होता स्वाहाकारो हुता हुते जनार्दनो जनानंदो नरो नारायणोऽम्बुदः संदेहनाशनो वायुर्धन्वी सुर नमस्कृतः विग्रही विमलो विन्दुर्विशोको विमलद्युतिः द्युतिमान द्योतनो विद्युविद्वात्मा विदितो बलि धर्मदो हिमदो हास कृष्णवत्मा सुराजितः सावित्रे भावितो राजा विश्वामित्रो गणैर्विराट् सप्तार्चे सप्ततुर्ग सप्तलोकन् नमस्कृतः संपूर्णतः जगन्नाथ सुमना शोभन प्रियः सर्वात्मा सर्वकृत सृष्टि शक्तिमान सप्तमी प्रियः सुमेधा मेदिको मेध्यो मेधावी मधुसूदनः अंगिरः पथिकालज्ञो धूमकेतु सुकेतनः सुखी सुखप्रद सौख्य कांति कांति प्रियो मुनिः संतापन संतपन आतपस्तपसां पतेः उमापते सहस्रांशो प्रियकारे प्रियंकरः प्रीतिर्विमन्योर्दोत्तरखञ्जनो जगतां पतेः जगत्पिता प्रीतिमना सर्वः खर्वो गुहोचलः सर्वगो जगदानन्दो जगन्नेता सुरारिः श्रेयस्करो ज्यायान् महान् उत्तमोत्तममुद्भवः उत्तमो मेरुमेयोऽथ धरणो धरणीधरः धराध्यक्षो धर्मराजो धर्मप्रवर्तकः रथाध्यक्षो रथगतिस्तरुणरस्तनीलो नलः उत्तरोऽनुतरस्तापि अवाक्पतिरपां पतेः पुण्यसंकीर्तनः पुण्यो हेतुर्लोकत्रयाश्रयः स्वरभानुर्विगतानन्दो विशिष्टोत्कृतकर्मकृत् व्याधिप्राणनाशन क्षेम सूर सर्वजिताम्बरः एकरथो रथाधीश पिता शनैश्चरस्य हि वैवस्वत गुरुर्मृत्युर्धर्म नित्यो महाव्रतः प्रलम्बहार संचारे प्रद्योतो द्योतितानलः संतापहत परो मंत्रो मंत्रमूर्तिर्महाबलः श्रेष्ठात्मा सुप्रियः शत्रुमरुतामीश्वरेश्वरः संसार गति विचेत्ता संसारार्णवतारकः सप्तजिह्व सहस्रार्ची रत्नगर्भो पराजितः धर्मकेतुरमेयात्मा धर्म वरप्रदः लोकसाक्षी लोकगुरुर्लोकेशश्चण्डवाहनः धर्मयूपो यूपवृक्षो धनुष्पाणिर्धनुर्धरः पिनाकध्रङ्महोत्स्याहो महामायो महासनः वीरः शक्तिमतां श्रेष्ठः सर्वशस्त्रभृताम्बरः ज्ञानगम्यो दुराध्यक्षो लोहितांगो विवर्धनः खगोन्धो धर्मदो नित्यो धर्मकृच्चित्रविक्रमः भगवानत्तमान् मन्त्रक्षरो नीलोहितः एकोनेकस्त्रयी काल सविता समितिञ्जयः सार्गधन्वानलो भीम सर्वप्रहरणायुधः सुकर्मा परमेष्टि च नागपाली दिवि स्थितः वदान्यो वासुकिर्वैद्यः आत्रेयोऽथ पराक्रमः द्वापर परमोद्धारः परमो ब्रह्मचर्यवान् उदीच्येषो मुकुटि पद्महस्तो हिमांशुभृत् सितः प्रसन्नवदनः पद्मोदरनिभाननः सायं दिवादिव्यपुरनिर्देश्यो महालयः महारथो महानीश शेष सत्त्वरजस्तमः धृतात्तपत्र
शास्त्र प्रतिमो विमर्शे निर्णयः स्थितः अहिंसक शुद्धमतिर्द्वितीयो विवर्धनः सर्वदो धनदो मोक्षो विहारी बहुदायकः चारुरात्रिहरो नाथो भगवान् सर्वगोभ्यः मनोहर वपो शुभ्र शोभन सुप्रभावनः सुप्रभाव सुप्रताप सुनेत्रो दिग्विजित्पतिः राज्ञी प्रिय शब्द करो गृहे सस्तित्रावः सैंहिकेय रिपुर्देवो वरदो वरनायकः चतुर्भुजो महायोगी योगीश्वरपतिस्तथा अनादिरूपोदितिरो रत्नकान्ते प्रभामयः जगद्री जगत्प्रदीपो विस्तीर्णो महाविस्तीर्ण मंडलः एक चक्ररथ स्वर्ण शरीर धृक् निरालंबो नगो धर्मकृत प्रभागकृत धर्मात्मा कर्मणः साक्षी प्रत्यक्ष परमेश्वरः मेरुसेवी सुमेधावी मेरु रक्षा करो महान् आधारभूतो रतिमास्तथा च धन्यधान्यकृत पाप संताप हरता च मनोवांछितदायकः रोगहरता राज्यदायिनी रमणी युगणोन्नणी कालत्रयानंत रूपो मुनिवृंद नमस्कृतः संध्यारागकरः सिद्ध संध्यावंदन वंदितः साम्राज्यदान निरत सामाराधन वशोषवान् भक्त दुःखक्षयो भवसागरतारकः भयापरता भगवन्नाम प्रमेय पराक्रमः मनुस्वामी मनुपतिर्मान्यो मन्त्वराधिपः फलश्रुतिः एतत्ते सर्वमाख्यातं यन्मा त्वं परिपृच्छसि नाम्ना सहस्रं सवितु पराशर्यो यदाह मे धन्यं यशस्यमायोख्यं दुःखस्वप्ननाशनं बन्धमोक्षकरं चैव भानुर्नाम्ना नामानुकीर्तनात् यस्त्विदं शृणुया नित्यं पठेद्वा प्रियतो नरः अक्षयं सुखं मन्नाद्यं भवेत् तस्योपसादितं नृपाग्नि तस्कर भयं व्याजितो न भयं भवेत् विजयी च भवे नित्यमाश्रयं परमाप्नुयात् कीर्तिमान् सुभगो विद्वान् स सुखी प्रियदर्शनः जीवेद्वर्षशतायुश्च सर्वव्याधि विवर्जितः नाम्ना सहस्रमिदमन्शुमतः पठेद्यः प्रातः शुचिर्नियमयमान् सुसमृद्धियुक्तः दूरेण तं परिहरन्ति सदैव रोगाः भूताशुपर्णमिव सर्वमहोरगेन्द्राः इति श्री भविष्यपुराणे सप्तमकल्पे श्री भगवन् सूर्यस्य सहस्रनाम स्तोत्रम् सम्पूर्णम्। ओम श्री सूर्य सहस्रनाम स्तोत्रम्। अस्य श्री सूर्य सहस्रनाम स्तोत्रस्य वेदव्यास ऋषिः अनुष्टुप् छन्दः सविता देवता सर्वाभीष्ट सिद्ध्यर्थे जपे विनियोगः ध्यानम् ध्येयः सदा सवित्रमण्डलमध्यवर्ती नारायणः सरसिजासन सन्निविष्टः केयूरवान् मकरकुण्डलवान् किरीटी हारी हिरण्यमय वपुर्धृतशङ्खचक्रः स्तोत्रम् ॐ विश्वविद्युत्कर्ता विश्वात्मा विश्वतोमुखः विश्वेश्वरो विश्वयो निर्नियतात्मा जितेन्द्रियः कालाश्रय कालकर्ता कालः कालनाशनः महायोगी महासिद्धिर्महात्मा सुमहाबलः प्रभुर्विभुर्भूतनाथो भूतात्मा भुवनेश्वरः भूतभव्यो भवितात्मा भूतान्तःकरणं शिवः शरण्यः कमलानन्दो नन्दनो नन्दवर्धनः वरेण्यो वरदो योगी सुसंयुक्तः प्रकाशकः प्राप्तयानः परप्राणः भूतात्मा प्रियतः प्रियः नयः सहस्रपात् साधुर्दिव्यकुण्डलमण्डितः अव्यङ्गधारी धीरात्मा सविता वायुवाहनः समाहितमदिदाता विधाता कृतमण्डलः कपर्दी कल्पपाद्रुद्रः सुमना धर्मवत्सलः समायुक्तो विमुक्तात्मा कृतात्मा कृतिनाम्बरः अविचिन्यतपुः श्रेष्ठो महायोगी महेश्वरः कान्तः कामिरादित्यो नियतात्मा निराकुलः कामः कारुणिकः कर्ता कमलाकरबोधनः सप्तिरचिन्त्यात्मा महाकारुणिकोत्तमः संजीवनो जीवनाथो जयो जीवो जगत्पते अयुक्तो विश्वनिलयः संविभागी वृषध्वजः वृषाकपि कल्पकर्ता कल्पान्तकरणो रविः एकचक्ररथो मौनी सुरथो रथिनाम्बरः
सक्रोधनो रश्मिमाली तेजवारिस्वायसुः दिव्यकृदिन् कृद्यो देवो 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 दिवस्पतिः दीननाथो हरो होता दिव्यबाहुर्दिवाकरः यज्ञो यज्ञपतिः पूखा स्वर्णरेता परावरः परापरज्ञस्तरिणिं सुमाली मनोहरः प्राज्ञपतिः सूर्य सविता विष्णुरंशुमान् सदा गतिर्गन्धर्वो विदितो विधिरासुगः पतङ्गः पतगः स्थाणुर्विहङ्गो विहगो वरः हरियस्सो हरिताश्वश्च हरिदस्सो जगत्प्रियः त्र्यम्बकः सर्वदमनो भावितात्मा विसग्वरः आलोकलोकनाथो लोकालोकनमस्कृतः कालः कल्पान्तको वनिस्तपनः सम्प्रतापनः विलोचनो विरूपाक्षः सहस्राक्षः पुरन्दरः सहस्रस्मिर्मिहरो विविधाम्बरभूषणः खगः प्रतर्दनो धन्यो अयगो वाग्विशारदः श्रीमान् शिशिरो वाग्मी श्रीपति श्रीनिकेतनः श्रीकण्ठः श्रीधरः श्रीमान् श्रीनिवासो वसुप्रदः कामचारी महामायो महोग्रो विदितामयः तीर्थक्रियावान् सुनयो विभक्तो भक्तवत्सलः कीर्तिकरो नित्य कुण्डली कवचीरथी हिरण्यरेता सप्तास्व प्रियतात्मा परं तपः बुद्धिमानमरश्रेष्ठो जिष्णुः पाकशासनः समुद्रो धनुदोधाता मान्धाता कस्मलापः तमोघ्नो ध्यान्तः वह्निर्होतान्तः करणो गुः पशुमान् प्रियतानन्दो भूतेश श्रीमतांवरः नित्योदितो नित्यरथ सुरेश सुरपूजितः अजितो विजितो जेता जन्मस्थावरात्मकः जीवानन्दो नित्यगामी विजेता विजयप्रदः पर्जन्योऽग्निः स्थितस्तेयः स्थविरोथ निरञ्जनः प्रद्योतनोरथारूढ सर्वलोकप्रकाशकः ध्रुवो मेषी महावीर्यो हंस संसारतारकः सृष्टिकर्ता क्रिया हेतुर्मार्तण्डो मरुताम्बतिः मरुत्वान्दहनस्तष्ट्वा भर्गो यरुमाकपिः वरुणेशो जगन्नाथ कृतकृत्य सुलोचनः विवस्वान् भानुमान् कार्यः कारणस्तेजसां निधिः असङ्गामी तिग्मासुरधर्मांसुरदीप्तिदिधिः सहस्रदीतिर्वर्धघ्नः सहस्तान् सुरदिवाकरः गवस्तिमान्दीधितिमान्स्त्रग्वी मणिकुलद्युतिः भास्करः सुरकार्यज्ञः सर्वज्ञेश्चिणदीतिः सुरज्येष्ठः सुरपतिर्बहुज्ञो वचसां पतिः तेजो निधिर्बृहत्तेजा बृहत्कीर्तिर्बृहस्पतिः अहिमानूर्जितो धीमानामुक्तः कीर्तिवर्धनः महावैद्यो गणपतिर्धेनेशो गणनायकः तीव्रप्रतापनस्तापी तापनो विश्वतापनः कार्तस्वरो हृति हृषिकेशः पद्मानन्दो तिनन्दितः पद्मनाभो मृताहार स्थितिमान् केतुमान्नभः अनाद्यन्तोच्युतो विश्वामित्रो घृणिर्विराट् आमुक्तकवचो वाग्मी कञ्चुकी विश्वभावनः अनिमित्तगतिः श्रेष्ठ शरण्यः सर्वतोमुखः विगाही वेणुरस समायुक्तः समाकृतुः धर्मकेतुर्धर्मरतिः संहर्ता सम्ययो रमः यमः प्रणतार्तिहरो वायो सिद्धकार्यो जनेश्वरः नभो विहागनः सत्य सवितात्मा मनोहरः हरिहरिर्हरो वायुऋतुः कालानलिद्युतिः शुकशेभ्यो महातेजा जगतामेककारणं महेन्द्रो विष्णुतः स्तोत्रं स्तुतिहेतुः प्रभाकरः सहस्रकर आयुष्मान् अरोष सुखदः सुखे व्याधिः सुखदः सौख्यं कल्याणः कलतां वरः आरोग्यकारणं सिद्धिर्वृद्धिर्बृहस्पतिः हिरण्यरेता आरोग्यं विद्वान् बन्धो बुधो महान् प्राणवान् धृतिमान् धर्मो धर्मकर्ता रुचिप्रदः सर्वप्रिय सर्वसः सर्वशत्रुविनाशनः प्रांशुर्विद्योतनोद्योता सहस्रकिरणाकृति केयूरीभूषणोद्भासी भासितो भासनोन्नलः शरणार्थ्यहरो होता खद्योतः खगसत्तमः सर्वद्योतेतो भवद्योतः सर्वद्युतिकरो मतः कल्याणः कल्याणकरः कल्यकरः कविः कल्याणकृत कल्यवपुः सर्वकल्याणभाजनम् शान्तिप्रियः प्रसन्नात्मा प्रशान्तः प्रशमप्रियः उदारकर्मा सुनयः सुवर्चा वर्चसोज्ज्वलः वर्चस्वी वर्चसामी शस्त्रैलोक्येशो वसानुगः तेजस्वी सुयसा वर्ष्मि वर्णाध्यक्षो बलिप्रियः यशस्वी तेजोनिलयस्तेजस्वी प्रकृतिस्थितिः आकाशगः शीघ्रगतिरासुगो गतिमान् खगः
गोपतिर्ग्रह देवेशो गोमानेक प्रभञ्जनः जनिता प्रजनो जीवो दीप सर्वप्रकाशकः सर्वसाक्षी योगनित्यो नभस्वानरसुरान्तकः रक्षोन्घ्नो विघ्नस्मनः क्रीटी सुमनः प्रियः मरीचिमाली सुमते कृताभिख्य विशेषकः शिष्टाचार शुभाचार स्वराचारात् तत्परः मंदारो मठरो माठरो वेणुः क्षुधापः क्षमापतिर्गुरुः सुविष्टो विशिष्टात्मा विधेयो ज्ञानशोभनः महाश्वेत प्रियोज्ञेय सामगो मोक्षदायकः सर्ववेद प्रगीतात्मा सर्ववेदलयो महान् वेदमूर्तिश्चतुर्वेदो वेदभृद्वेगपारगः क्रियावानशितो जिष्णुर्वरीयान् सुरवरप्रदः व्रतचारी व्रतधरो लोकबन्धोरलङ्कृतः अलङ्काराक्षरो वेद्यो विद्यावान् विदिताशयः आकारो भूषणो भूष्यो भूष्णुर्भुवनपूजितः चक्रपाणिर्ध्वजधरः सुरेशो लोकवत्सलः वाग्मीपतिर्महाबाहो प्रकृतिर्विकृतिर्गुणः अंधकारापः श्रेष्ठो युगावरतो युगाधिकृत् अप्रमेयः सदा योगे निरहङ्कारः ईश्वरः शुभप्रदः शुभशास्ता शुभकर्मा शुभप्रदः सत्यवान् श्रुतिष्मानुश्चरणकारो वृद्धिरो नलः बलवृद्धलो वर्धमानतिमान् बलिनाब्बरः अनङ्गो नागराजेन्द्रः पद्मयो निर्गणेश्वरः संवत्सर ऋतुर्नेता कालचक्रप्रवर्तकः पद्मेक्षणः पद्मयोनिं प्रभावानमरः प्रभुः सुमूर्तिः सुमतिः सोमो गोविन्दो जगदादिजः पीतवासा कृष्णवासा दिग्वासा स्त्रियादिगः अतीन्द्रियोनेकरूपः स्कन्दः परपुञ्जयः शक्तिमानः जलदृग्भास्वान् मोक्षहेतुरयो निजः सर्वदर्शी जितादर्शो दुःस्वप्नशुभानसान्नासनः माङ्गल्यकर्ता तरणिर्वेगवान् कश्मलापः स्पष्टाक्षरो महामन्त्रो विशाखो यजनप्रियः विश्वकर्मा महाशक्तिर्द्युतिरीशो विहङ्गमः विचक्षणो दक्ष इन्द्र प्रत्यूष प्रियदर्शनः अखिन्नो वेदनिलयो वेदविद्विजाशयः प्रभाकरो जितरिपुः सुजनोऽरुणासरासारथि पुनासी सुरतः स्कन्दो महितोमभितो गुरुः ग्रहराजो ग्रहपतिर्ग्रह नक्षत्रमण्डलः भास्करः सतानन्दो नन्दनो नरवाहनः मङ्गलोऽथ मङ्गलावान् माङ्गल्यो मङ्गलावः मङ्गल्यचारुचरितशीर्णः सर्वव्रतो व्रते चतुर्मुख पद्ममाली पूतात्मा प्रणतार्तिः अकिञ्चनः सतामीशो निर्गुणो गुणवाञ्चुचिः सम्पूर्ण पुण्डरीकाक्षो विधेयो योगतत्परः सहस्रांशो कृतुमते सर्वज्ञ सुमते सुवाक् सुहानो माल्यधामा कृताहारो हरिप्रियः ब्रह्मा प्रचेता प्राथित प्रयतात्मा स्त्रियात्मकः शतबिन्दु शतमुखो गरीयानलल्लभप्रभः धीरो महत्तरो विप्र पुराण पुरुषोत्तमः विद्या राजाधिराजो हि विद्यावान् भूतिदः स्थितः अनिर्देश्य पपु श्रीमान् विपात्मा बहुमङ्गलः स्वस्थिरः स्वतः स्वर्णो मोक्षदो बलिकेतनः निर्द्वन्द्वो द्वन्द्वः स्वर्गः सर्वगः संप्रकाशकः दयालु सूक्ष्मधि शान्तिः क्षेमा क्षेमस्थितिप्रियः भूधरो भूपतिर्भक्ता पवित्रात्मा त्रिलोचनः महावराः प्रियकृत्यात्ता भोक्ता भयप्रदः चक्रवर्ती धृतिकरः सम्पूर्णो अथ महेश्वरः चतुर्वेदधरो चिन्त्यो विनिन्द्यो विविधासनः विचित्रतेकाकी सप्तशक्ते परात्परः सर्वोदधिस्थितिकरः स्थितिस्थेयः स्थितिप्रियः निष्कलः पुष्कलो विभुरो वसुमान् वाशवप्रियः वसुमान् वाशवस्वामी वसुधामा वसुप्रदः बलवान् ज्ञानवांस्तत्त्वमोङ्कारस्थिपुरस्थितः संकल्पयोर्निधिनकृत भगवान् कारणापः नीलकण्ठोद्धनाधश्चतुर्वेदप्रियं वदः वटकारोद्गता होरा होता स्वाहाकारो हुताहुते जनार्दनो जनानन्दो नरो नारायणोऽम्बुदः सन्देहनाशनो वायुर्धन्वी सुरनमस्कृतः विग्रही विमलो विन्दुर्विशोको विमलद्युतिः द्युतिमान् द्योतनो विद्युविद्वात्मा विदितो बली धर्मदो हिमदो हास कृष्णवत्मा सुराजितः सावित्रे भावितो राजा विश्वामित्रो गणिर्विराट् सप्तार्चे सप्ततुर्ग सप्तलोकन्नमस्कृतः सम्पूर्णतः जगन्नाथ सुमना शोभनप्रियः
सर्वात्मा सर्वकृत सृष्टि शक्तिमान सप्तमी प्रिय सुमेधा मेदिको मेध्यो मेधावी मधुसूदनः अंगिरः पथे कालज्ञो धूमकेतु सुकेतनः सुखी सुखप्रद सख्य कांति कांति प्रियो मुनि संतापन संतपन आतपस्तपसां पतेः उमापते सहस्रांशो प्रियकारे प्रियंकरः प्रीतिर्विमन्योर्दोत्तर खंजनो जगतां पतेः जगत्पिता प्रीतिमना सर्व खर्वो गुहोचलः सर्वगो जगदानंदो जगन्नेता सुरारिः श्रेयस्करो ज्यायान् महान् उत्तमोत्तममुद्भवः उत्तमो मेरुमेयोऽथ धरणो धरणीधरः धराध्यक्षो धर्मराजो धर्मप्रवर्तकः रथाध्यक्षो रथगतिस्तरुणरस्तनीलो नलः उत्तरोऽनुतरस्तापि अवाक्पतिरपां पतेः पुण्यसंकीर्तनः पुण्यो हेतुर्लोकत्रयाश्रयः स्वरभानुर्विगतानन्दो विशिष्टोत्कृतकर्मकृत् व्याधिप्राणनाशन क्षेम सूर सर्वजितांबरः एकरथो रथाधीश पिता शनैश्चरस्य हि वैवस्वत गुरुर्मृत्युर्धर्म नित्यो महाव्रतः प्रलम्बहार संचारी प्रद्योतो द्योतितानलः संतापहत परो मंत्रो मंत्रमूर्तिर्महाबलः श्रेष्ठात्मा सुप्रियः शत्रुमरुतामीश्वरेश्वरः संसार गति विचेत्ता संसारार्णवतारकः सप्तजिह्व सहस्रार्ची रत्नगर्भो पराजितः धर्मकेतुरमेयात्मा धर्माधर्म वरप्रदः लोकसाक्षी लोकगुरुर्लोकेशश्चण्डवाहनः धर्मयूपो यूपवृक्षो धनुष्पाणिर्धनुर्धरः पिनाकध्रंग महोत्स्याहो महामायो महासनः वीरः शक्तिमतां श्रेष्ठ सर्वशस्त्रभृतांबरः ज्ञानगम्यो दुराध्यक्षो लोहितांगो विवर्धनः खगोन्धो धर्मदो नित्यो धर्मकृत चित्रविक्रमः भगवानत्तमान् मंत्रक्षरो निर्लोहितः एकोनेकस्त्रयी काल सविता समितिञ्जयः सार्गधन्वाननो भीम सर्वप्रहरणायुधः सुकर्मा परमेष्टि च नागपाली दिवि स्थितः वदान्यो वासुकिर्वैद्यः आत्रेयोऽथ पराक्रमः द्वापर परमोद्धारः परमो ब्रह्मचर्यवान् उदीच्येषो मुकुटि पद्महस्तो हिमांशुभृत् सितः प्रसन्नवदनः पद्मोदरनिभाननः सायं दिवादिव्यपुर निर्देश्यो महालयः महारथो महानीश शेष सत्वरजस्तमः धृतात्तपत्र प्रतिमो विमर्शे निर्णयः स्थितः अहिंसक शुद्धमतिरिद्वितीयो विवर्धनः सर्वदो धनदो मोक्षो विहारी बहुदायकः चारुरात्रिहरो नाथो भगवान् सर्वगोव्ययः मनोहर वपो शुभ्र शोभन सुप्रभावनः सुप्रभाव सुप्रताप सुनेत्रो दिग्विजित्पतिः राज्ञी प्रिय शब्द करो गृहे सस्तित्रावः सैंहिकेयरिपुर्देवो वरदो वरनायकः चतुर्भुजो महायोगी योगीश्वरपतिस्तथा अनादिरूपोदितिरो रत्नकान्ते प्रभामयः जगद्री जगत्प्रदीपो विस्तीर्णो महाविस्तीर्ण मंडलः एक चक्ररथ स्वर्णरथ स्वर्ण शरीरधृक् निरालंबो नगो धर्मकृत प्रभावकृत धर्मात्मा कर्मणः साक्षी प्रत्यक्ष परमेश्वरः मेरुसेवी सुमेधावी मेरु रक्षा करो महान् आधारभूतो रतिमास्तथा च धन्यधान्यकृत पाप संताप हरता च मनोवांछितदायकः रोगहरता राज्यदायिनी रमणी युगणो नृणी कालत्रयानंत रूपो मुनिवृंद नमस्कृतः संध्यारागकरः सिद्ध संध्यावंदन वंदितः साम्राज्यदान निरत सामाराधन वशोषवान् भक्त दुःखक्षयो भवसागरतारकः भयापरता भगवन्नाम प्रमेय पराक्रमः मनुस्वामी मनुपतिर्मान्यो मन्त्वराधिपः फलश्रुतिः एतत्ते सर्वमाख्यातं यन्मा त्वं परिपृच्छसि नाम्ना सहस्रं सवितु पराशर्यो यदाह मे धन्यं यशस्यमायोख्यं दुःखस्वप्ननाशनं बन्धमोक्षकरं चैव भानुर्नामानुकीर्तनात् यस्त्विदं शृणुया नित्यं पठेद्वा प्रियतो नरः अक्षयं सुखं मन्नाद्यं भवेत् तस्योपसादितं नृपाग्नि तस्कर भयं व्याजितो न भयं भवेत् विजयी च भवे नित्यमाश्रयं परमाप्नुयात् कीर्तिमान् सुभगो विद्वान् स सुखी प्रियदर्शनः जीवेद्वर्षशतायुश्च सर्वव्याधि विवर्जितः नाम्ना सहस्रमिदमन्सुमतः पठेद्यः प्रातः शुचिर्नियमयमान् सुसमृद्धियुक्तः दूरेण तं परिहरन्ति सदैव रोगाः भूता सुपर्णमिव
सर्वमहोरगेन्द्रः इति श्रीभविष्यपुराणे सप्तमकल्पे श्रीभगवन् सूर्यस्य सहस्रनाम स्तोत्रं सम्पूर्णम्।